श्रीलक्ष्मी सहस्रे शान्तिस्तबकः एकादशः त्रायताम् आजताक्षं प्रति धामकाम् प्रसालयम् मदागसाम् प्रतीकारे महतामपि यत्क्षमा त्राजतामाजताक्षन्त धामतामरसालयम् मदागसाम् प्रतीकारे महतामपि यत्क्षमा अपराधपरम् पराम् अपाराम् अहमेवम् यदि नाम नाचरेयम् कमलायतने क्षमागुणस्ते कथमात्मानम् अथौ लभे समातः महताम् मम घोरकिल्बिषाणाम् इह निर्वेश गवेषणापि दूरे पततामवलम्बनाय मातः भवपङ्के वतनः तव क्षमातः फणिशेखर शैलनाथकान्ते भवती मूर्तिमती क्षमैव नूनम् अभवत् कथम् अन्यथा नपाः तव कोपप्रभवाय वार्यसोऽपि भवतीं पति विश्वमातरम् भवसिन्धोः शरणार्थमातरम् स्वमहम् दिशामि रक्षमाम् अपराधेषु समाचर क्षमाम् मातः क्षमा तव सखी मधुवैरिकान्ते ख्यातः क्षमा धरतया निलयः सशेषः त्वं तु क्षमा निधिरतः शतमागसं मे क्षन्तुं तवोचितम् अशेषत एव तावती नित्यं स्वकृत्यम् अवशादपि न त्यजामि कृत्यं
ಗುಣಕ್ಷರ ನಯಾದಪಿ ನಾಚರಾಮಿ ಅತ್ಯಂತಮಿತ್ಥಂ ಅಪರಾಧ ಮಹೋದಧೇರ್ಮೇ ಸತ್ಯಂ ಶಪೇ ಶರಣಮಂಬ ತವ ಕ್ಷಮೈವ. ಅಸ್ಮತ್ಕೃತಾಂ ಅತಿತರಾಂ ಅಪರಾಧ ಪಂಕ್ತಿಂ ಯನ್ಮೃಷ್ಯತೆ ಜನನಿ ತತ್ ನ ವಿಸ್ಮಯೋ ನಃ ಏವಂ ವಿಥೋಪಿ ವಿಲಂಘಯಿಷೇ ಭವಂತ್ಯಪಿ ತತ್ಕ್ಷಮಾಹಿ ತವಕಸ್ಯ ನ ವಿಸ್ಮಯಾಯ. ತತ್ ವಿಚಿತ್ರ ಚರಿತನು ಗುಣಾನಿ ತೀಕ್ಷ್ಣೇ ದಾತುಂ ಫಲಾನಿ ದಯಿತೆ ತವ ಬದ್ಧ ದೀಕ್ಷೇ ಕಸ್ಯೇಹ ಜೀವಿತ ಕಥಾ ಕಲಶಾಬ್ಧಿಕನ್ಯೇ ಕ್ಷಾಂತಿಂ ನ ಚೇತ್ ನಯಸಿತಂ ವಿವಿಧೈರುಪಾಯೈಃ ಅಕ್ಷಾಂತಕಾರಿಣಿ ದಶಾಸ್ಯವಧೋಕ್ತಿದೃಪ್ತೇ ಭಕ್ಷಾಯ ರಾಕ್ಷಸವಧೂ ಅಭಿಯಾಚಮಾನೆ ಹಂತ ಕ್ಷಮೋದಯ ಜುಷೋಪಿ ಅನುಕಂಪಯೈವ ನಕ್ಷತ್ರನಾಥ ಸಹಜೇ ತವ ನ ಕ್ಷಮಾಭೂತಿ ಧನಪತಿ ಪುರುಹೂತ ಸ್ಥಾಣು ವೇದೋ ಮುಖಾನಾಂ ಅಪಿ ಚ ದಧತಿ ಶಾಂಪಂ ಸಂಪದ ಸಂಪ್ರದಾಯಂ ಇತಿ ಗತಿಮವಬುತ್ ಶಾಪಿ ಅರ್ಥಕಾಮಾಭಿಲಾಷಾತಿ ಅಜಹದಘಶತಂ ಮಾಂ ರಕ್ಷಮಾತಃ ಕ್ಷಮಾತಃ ಅನಿಶಮುಪಚಿತಾನಾಂ ಆಗಸಾಂ ಭೂಯಸಾಂ ಮೇ ನಿಗಮ ವಿತತಿರೀಷ್ಟೇ ನಿಷ್ಕೃತಿಂ ನಾಧಿಧಾತುಂ ಪ್ರಭವತಿ ಫಲಮೇಷಾಂ ಪದ್ಮೋ ನದಾತುಂ ಕಲ್ಪ
जलधिकन्ये शान्तिरेवेह युक्ता अमित दुरित कृभ्यो नित्यमस्मादृशेभ्यः हतहित चरितेभ्यो हन्त कुप्यं समुच्चैः नियतमनुगुणेन न्याययुक्तेन पद्मे कलयसि वचनेन क्षान्तिमन्तं प्रभुंतं कलयति मनसा वा कर्मणा वा गिरा वा मधुरिपु महिले यति मादृशो नित्यमागः तदिदमग्नयन्ति त्रायसे संस्रुतेर्न शरणमिति गिरैव स्वामिनं क्षामयन्ति नव नवमपाधं साधयित्वा खलत्वात् जननि कृतवतो मे माधवं क्रोधवन्तं वरुणनिलयकन्ये क्षान्तिमत्या भवत्याः शरणवरणतोऽन्यति केवलं नावलम्ब प्रथितमसि वर्गैः आगसां रागसान्द्रे मयि यदि तु विधत्से नानुकम्पाम् अकम्पाम् उपचितिमतिचित्राम् येन सो मेन सोढुम् प्रभवति स भवत्या नायको ज्येयको वः रचयति यद्यं ते नेतराजः स्वराजः तदखिलमपि मृष्यन् त्राहि दीनं त्वमेनम् ननु क इह विमर्षे नापराधीति शौरेः कलश जलधिकन्ये
karnayor varnayocchaihi jala jatila paditvati deepti krishno palalya Akriti ruru kataka shrihi Ujjvalan mekhalabha Vartama vanmala Alankrita sthana jushta Vahasi hari purandhri Tvam kshamabhritvam arham Paparanya hiranya dana vavapu Yapatana prajvalati Kopato pakriti dasam bhavanavat Jwala karala nasam Devajyairati dushkara prasadhanam Devam Nrisimham Rame Kshantim Nitapati Kshanena Bhavati Kinte Param Tushkaram Niyantaya Padme Niravadhi Duragas Satatritam Aparyaptam Janatyakhila Nirayavratamapinah Saeshat Tvadvata Satalamapi Sodhvapacharitam Thalam Veti Svalpam Tadapi Sharano Ter Nijapadam Kshamam Murtam Udyat Karacharana Yogam Cha Karunam Hatavadyam Vidyam Avayavavim Ambhavatim Samashritya Patya Judayadhana Dhanyadi Nibido Bidauja Sampat Tim parihasati gumavapi janah kshante mantau janani sakale kshamyatam shabdamat
भूयो भूयः कमपि नित्यं पाप्मनां निर्मिमानः वक्तुं लज्जे पुनरपि सहस्वेति स्वाराशिकन्ये शान्तिं सात्वां कदपि नयते काप्यकम्पानुकम्पा कादाचित्क प्रपदनजुहां काङ्क्षितान् पुरुषार्थान् अत्रामुत्र प्यखिल जननी प्राणिनामर्पयन्ती सन्त्यज्य त्वाम् अपकृतिशतैः अप्यशुष्यत् कटाक्षाम् भिक्षाकीन्तु प्रसभमपराम् देवताम् सेवताम् कः कृत्या कृत्य त्यजनकरणोत् स्वाहिनाम् मादृशानाम् को वा दोषः कमलनिलये क्षमायात् स्वदोषः येनैः तस्याः क्वचिदविषयो नापराध समस्तीति उद्यद्धैर्या वयमति बहून् आचरामोपचाराणि अशेषैर्निर्वेशैः अखिलनरकावल्यनुभवैः अघ्रौघान् आस्माकानि अति भृशम् अशक्यापनयनानि क्षमस्वेत्युक्त्यैव क्षपयति मधुध्वंसि दयिते क एष क्षान्त्यात्मा कथय निरुपाख्यस्तव गुणः निर्मातुं प्रभवेन कर्म न वयम् नित्यं किमप्यन्ततः यत्खल्वाचमनम् तदप्यकुशलाः कर्तुम्
यथाचोदनम् दूरे ज्ञानकथा तथापि तु तव अक्षामक्षमावेदिनः जानीमो नमसैव देवि सुगमौ स्वर्गापवर्गावपि कथयामि सारम् इह किं कथया परमन्ययार्थित भवो परमम् क्षमयात्वमेतम् अभिरक्षमया विहितानि मा गणय देवि चिता निगमविहितं प्रायश्चित्तं मदीय महाम्हताम् निरसनकृते मालं मातस् तव क्षमया विना गुरुतरम् अयः पिण्डं गर्वति निगीर्णमहो रमे किमु जरयितुं सत्तं शुण्ठि कषाय निषेवणम् भगवति वपुश्चेतो वाग्भिः प्रतिक्षणमार्जितम् नवनवमिमम् पापस्तोमम् क्षमस्व मम स्वयम् कटकतर्व क्रीडदंष्ट्रा युगी विकृताननम् पुनरपि यथा नोपश्येयम् भयङ्करमन्तकम् सह मानाहरहर्मे सहस्रमाजांसि सागरेन्द्रसुते स्थापयसि मां दयालो शरणव्रज्याधि राज्यपीठे त्वम् सह मानाहरहर्मे सहस्रमागांसि सागरेन्द्रसुते स्थापयसि मां दयालो शरणव्रज्याधिराज्यपीठे त्वम्
इत्यात्रेय श्री वेंकटाध्वरि विरचिते श्री लक्ष्मी सहस्रे शांति स्तबतः एकादश संपूर्णः।